त्रयोविंशदशकं दशकं 23 महालक्ष्म्य अवतारम्। रम्भस्य पुत्रो महिषासुरः प्राक् तीव्रैस्तपोभिर्द्रुहिणात् प्रसन्नात् अबध्यतां पुंभिरवाप्य दृष्टो न मे मृते स्यादिति च व्यचिन्तित्। सचिक्षुराद्यैरसुरैः समेतः शक्रादिदेवान् युधि पद्मजं च रुद्रं च विष्णुं च विजित्य नाके वसन् बलाद्यज्ञः विर्जहार। चिरं भृशं दैत्यनिपीडितास्ते देवा समं पद्मजशङ्कराभ्याम् हरिं समेत्यासुरदौष्ट्यमूचुः त्वां संस्मरन् देवि मुरारिराह। सुरा वयं तेन रणेति घोरे पराजिता दैत्यवरो बलिष्ठः मत्तो भृशं पुंभिरवध्यभावान् नन्नस्त्रियो युद्धविचक्षणाश्च। तेजोभिरेका भवतीह नश्चेत् सैवासुरान् भीमफलानि हन्ता यथा भवत्येतदरं तथैव सम्प्रार्थयामोऽवतु नो महेशी। एवं हरौ वक्तरि पद्मजातात् तेजो भवद्राजसरक्तवर्णं शिवाद्भूतामसरौप्यवर्णं नीलप्रभं सात्विकमच्युता च। तेजांस्य भुवन विविधानि शक्रमुखामरेभ्यो मिषतो किलस्य संयोगतस्तान्यचिरेण मातः स्त्रीरूपमष्टादशहस्तमापुः। तत्तु त्वमासि शुभदे महालक्ष्मी आख्या जगन्मोहनमोहनाङ्गी त्वं ह्येव भक्ता भयदानदक्षा भक्तद्रुहां भीतिकरीं च देवी। सद्यस्त्वमुच्चैश्चकृषेटहासं सुराः प्रहृष्टा वसुधा च कम्पे चुक्षोभसिन्धुर्गिरयो विचेलुः दैत्यश्च मत्तो महिषश्चुकोप। त्वां सुन्दरीं चारमुखात् स दैत्यो विज्ञाय कामी विससर्जदूतं सचेश्वरीं दैत्यगुणान् प्रवक्ता त्वां नेतु कामो विपलोद्यमो भूत्। प्रलोभनैस्त्वां मथ देवशक्तिं ज्ञात्वापि वाक्यैरनुनेतु कामः एकैकशः प्रेषयति स्म दूतान् त्वां कामिनीं कर्तुमिमे न शेकुः। अवेहि मां पुच्छविषाणहीनं भारं वहन्तं महिषं द्विपादं हिंसन्ति मां स्वार्थिजनास्त्वमेव रक्षाकरी मे शुभदे नमस्ते। नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोऽस्तु ते। ॐ श्रीमात्रे नमः।